Hare Krishna, Krishna Krishna, Hare Hare. Jai Jai Radhe, Jai Shri Radhe, Jai Jai Radhe, Jai Shri Radhe, Radhe Radhe, Radhe Radhe, Radhe Radhe. Govind Damodar પાઠ. રાધે રાધે. આગ્રે કરુણા મંથાય પાંડવાનમ દુષ્શાસન હર્તા વસ્ત્રકેશા કૃષ્ણ તથા ક્રોશ નથા ગોવિંદ દામોદર માધવ્યાતિ. શ્રી કૃષ્ણ વિષ્ણુ મધુ કૈટવ ભારે, ભક્તાનુકમપિન ભગવાન મુરારે. ત્રયાસ્વ મામ કેશવ લોકનાથમ ગોવિંદ દામોદર માધવ્યાતિ. વિક્રેતૃ કામાખિલ ગોપકન્યા મુરારી પધારપિત ચિત્ત વૃત્તિ તથ્યાધિનકનમ મોહ વશાદવોચદ ગોવિંદ દામોદર માધવ્યાતિ. ઉલ્લુખલે સમભૂત ટન્નડુલાક્ષણ સંઘ્ર સદુયંતયો મુસલેહ પ્રમુગ્ધા ગાયંતિ ગોપ્યો જનિતાનુરાગઃ ગોવિંદ દામોદર માધવેતિ. કાચિત કારામભોજપુટે નિષણપણમ ક્રીડાશુકમ કિંશુકરક્તટુંડમ અધ્યાપાયામાસ સરોહરુરાક્ષી ગોવિંદ દામોદર માધવ્યાતિ. ગૃહે ગૃહે ગોપવધુ સમૂહ પ્રતિક્ષણમ પિતૃજરસારિકારણમ સખલ દીઉળનમ વાચયિતુનમ પ્રવત્તો ગોવિંદ દામોદર માધવ્યાતિ. પર્યા કિલ કાભાજમલમ કુમારમ પ્યસ્વાપર્યનતો ખિલ ગોપકન્યા જગુઃ પ્રબંધ સ્વરતાલબંધનમ ગોવિંદ દામોદર માધવ્યાતિ. રામાનુજમ વીક્ષણ કેલી લોલનમ ગોપી ગૃહીતવા નવતિ ગોલમ અભાલકનમ બાલ કમાજુહ ગોવિંદ દામોદર માધવ્યાતિ. વિચિત્ર વર્ણ ભરણી બેરા મે વિદેહી વક્રમભુજા રાજસિંહ સી સદા મદીયે રસને ગ્રજેહ ગોવિંદ દામોદર માધવ્યાતિ. અંકધિરુઢનમ શિશુ ગોપગુડનમ સ્તનમ દયતનમ કમલે કાનતમ સમોધ્યાયામાસ મુધા યશોદા ગોવિંદ દામોદર માધવ્યાતિ. કિરાનત ન મનતર વ્રજ જમાત મજવમ સ્વમ સમ અવસ્યસ્યે પશુપાલ બાલેહ પ્રેમાણ યશોદા પ્રજુ અવ કૃષ્ણ દામોદર માધવેતિ. યશોદા ગાઢ મુલ્લુખલેન ગોકંઠપોષણેન નિબધ્યમાનઃ રૂરોઢન મંદનમ નવનીતભોજી ગોવિંદ દામોદર માધવ્યાતિ. નિજારણે કણક કેલી લોલનમ ગોપીગૃહતા વા નવનીતગોલમ આમરધર્યપત્ય પાણી તલેન નેત્રે ગોવિંદ દામોદર માધવ્યાતિ. ગૃહે ગૃહે ગોપવધુ કદંબઃ સર્વઃ મિલિત્વા સમવાય યોગે પુણ્યાની નામાની પઠયંતિ નિત્યનમ ગોવિંદ દામોદર માધવ્યાતિ. મંદાર મૂલે વરનાભિરામમ વિમલલોચનમ. भादरे पूरित वेणुनादम गोपो गोपी जनः मध्यम संस्थनं गोविन्द दामोदर माधवेति उत्थाय गोप्योः पररात्राभागे स्मृत्वा यशोदा सुत बालैरखिलं गायन्ती प्रचैर्दधि मन्थयन्तो गोविन्द दामोदर माधवेति जगद्धोतः दत्तो नवनीतपिण्डो गृहे यशोदा विचिकित्सयन्ती उवाच सत्यं वद हे मुरारे गोविन्द दामोदर माधवेति अभयचर्ये गृहे युवती प्रबुद्धप्रेमप्रवाह दधि निर्मथनः गायति गोप्योऽथ सखीसमेतः गोविन्द दामोदर माधवेति। कच्चित् प्रभाते दधिपूर्णपात्रे निक्षिप्य मन्थनं युवती मुकुन्दम् आलोक्य गान विविधं करोति गोविन्द दामोदर माधवेति। क्रीडापरं भोजमज्जनार्थ हितैषिणी स्त्री तनुज यशोदा अजुह्वतः प्रेम परिपुलकाक्षी गोविन्द दामोदर माधवेति। सुखं शयानं निर्लय च विष्णुं देवर्षिमुख्या मुनयः प्रपन्नाः तेनाच्युते तन्मयतां व्रजन्ति गोविन्द दामोदर माधवेति। विहाय निद्रामरुणोदयं च विद्याय कृत्यानि च विप्रमुखाः वेदावसाने प्रपठन्ति नित्यं गोविन्द दामोदर माधवेति। वृन्दावने गोपगणाश्च गोप्ये विलोक्य गोविन्द वियोगखिन्नां राधानं जगः साश्रुविलोचनाभ्यानं गोविन्द दामोदर माधवेति। प्रभात सत्राचारगताः नु गावस्तः दुरक्षणार्थतयनं यशोदा प्रबोधयात् पाणितलेन मन्दं गोविन्द दामोदर माधवेति। प्रभावलशोभा इव दीर्घकेशा वातामभूपर्ण शनपूतदेहा मूले तारुण्यं मनुय पठन्ति गोविन्द दामोदर माधवेति। एवं रुब्रवाणा विरहातुरा भूषणं ब्रजस्त्रियः कृष्ण विषाक्तमानसाः विसुसज्य लज्जानं रुरुधनं सम सुस्वरं गोविन्द दामोदर माधवेति। गोपी कदा चिन्तमणि पितृजरस्थनं शुकं वाचो वाचयितुनं प्रवुक्ताः आनन्द कंद ब्रज चंद्र कृष्ण दामोदर माधवेति। गोवत्सल बाले शिशु ककाक पक्ष भनद्रन तत् बभोजदलयाक्ताक्षणं उवाच माता चिम्बुकनं गृहीतवान् गोविन्द दामोदर माधवेति। प्रभात काले वल्लवोघा गौरक्षणा दुत्र वेतदण्डाः आकारयामासुरननतः मादनं गोविन्द दामोदर माधवेति। जलाशय कल्लीयमर्दनाय यदा कदमभादम्पन्तन मुरारी गोपारङ्गान् कृशूरयेतह्य गोपा गोविंद दामोदर माधव्याति अक्रूर मासाध्य यदा मुकुंद श्रव पोत वार्थ मथुरां प्रविष्टा तदा सा पौरेरजयन्तिहितय भाषि गोविंद दामोदर माधव्याति कंसस्तिह दूतेन यदेव नीतु वृन्दावनानतादह वसुदेवसुनु रुरोध गोपी भवनस्य मध्ये गोविंद दामोदर माधवेति सरोवरे कलियानागबद्धनं शिशु यशोदातनस्य निशस्यः चक्रुर्लुण्ठनतिः पथि गोपबाला गोविंद दामोदर माधव्याति अक्रूरयाने यदुवंशनाथं संगच्छमान मथुरां निरीक्ष्य उचुरवियोगात् किल गोपबाला गोविंद दामोदर माधव्याति चक्रधन गोपी नलिनी वनानते कृष्ण नहीना कुसुमे श्यायना प्रफुल्ल नीलोलपल्लोचनाभ्यनं गोविंद दामोदर माधव्याति मातृपितृभ्यनं परिवार्यमाणा गृहे प्रविष्ट विललाप गोपी अगस्त्य माम पालाय विश्वनाथ गोविंद दामोदर माधवेति वृंदावनस्थनं हरिमाशु वृद्धवा गोपी गता कपि बन निशायां तत्रापय दुष्टति भयादवोचदः गोविंद दामोदर माधव्याति सुखं शयना निर्लय निजेपिः नमानि विष्णु प्रवदन्ति मर्त्याः ते निश्चिंत तन्मयन्ता व्रजन्ति गोविंद दामोदर माधव्याति सा निराक्षी म वलोक्या राधां रुरोध गोविंद वियोग खिल नाम सखी प्रफुल्लोत्पल लोचनाभ्यनं गोविंद दामोदर माधव्याति जीवे रसज्ञे मधुप्रियाय तवन सत्यं हितं तवान परम वदामि अवर्णेयथा मधुराक्षणाणि गोविंद दामोदर माधव्याति आतयन्ति काव्यादिहरं जनानं चिकित्सनं वेदविदो वन्दति संसार पात्रायनाश बीजनं गोविंद दामोदर माधव्याति ताताज्ञा गच्छन्ति रामचंद्र स लक्ष्मणे रण्यसर्ये ससीते चक्रांत रामस्य निजा जनित्री गोविंद दामोदर माधवेति एकाकिनी दंड कान नानतात सा नियमाना दशकंधारेण सीता तथा क्रंद धननयनाथा गोविंद दामोदर माधव्याति रामाद्युक्ता जनकात्मजा सा विचिन्तयन्ति हृदय राम रूपम रुरोध सीता रघुनाथ पाहि गोविंद दामोदर माधव्याति प्रसीद विष्णु रघुवंशनाथम सुरासुराणं सुख दुख हेतो रुरोध सीता तु समुद्र मध्ये गोविंद दामोदर माधव्याति अंतरजले ग्राह गृहीतपादो विसृष्टि किलष्टसमस्तबन्धुः तदा गजेन्द्रो नित्यारां जगाद गोविन्द दामोदर माधव्याति। हंसध्वजो शङ्खयुक्तो ददर्श पात्रं कटाहे प्रपतन्नमनेन पुण्यानि नामानि हरेर्जपतनं गोविन्द दामोदर माधव्याति। दुर्वासो वाकामुपेत्य कृष्णं चाब्रवीत् काननवासिनीशनम् अन्तःप्रविष्टं मनसा जुहाव गोविन्द दामोदर माधवेति। ध्याये हंसध्वजो शङ्खयुक्ते ददर्श पुत्रकहाटे प्रपन्तमेन पुण्यानि नामानि हरेर्जपन्त गोविन्द दामोदर माधव्याति। दुर्वाससोः वाक्यमुपेत्य कृष्ण चाब्रवीत् काननवासिनीशनम् अन्तःप्रविष्टं मानसा जुहा गोविन्द दामोदर माधव्याति। ध्याये सदा योगिभिर्प्रेमय श्रीणतार्हर श्रीणतिः तः पारिजातः कस्तूर काकलपीतनीलवर्ण गोविन्द दामोदर माधव्याति। संसार कूपे पतितोऽत्यगाधे मोहान्धणे विषयाभितपसे करावलम्बनं मम देह विष्णु गोविन्द दामोदर माधव्याति। तवामेव याचे मम देह जीवे सामगते दण्डधरे कृतान्तेः वाक्यमेव मधुरं सुभक्तायः गोविन्द दामोदर माधव्याति। भजस्वमन्त्रणं भवबन्धमुक्तये जीवे रसज्ञ सुलभनं मनोज्ञं द्वैपायनार्धेयर्मुनिभिः प्रजतनं गोविन्द दामोदर माधव्याति। गोपाल वंशीधर रूप सिन्धु लोकेश नारायण दीनबन्धो उच्चवस्वरेरसत्वनं वद सर्वदेव गोविन्द दामोदर माधव्याति। जीवे सदा भज सुन्दराणि नमानि कृष्णस्य मनोहराणि समस्त भक्तारति विनाशानि गोविन्द दामोदर माधव्याति। गोविंद गोविंद हरे मुरारी गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांग पाणे गोविंद दामोदर माधव्याति। सुखहावसाने तव विधमेव सारं दुःखवसाने तविदमेव गेयं देहवसाने तव देवमेव जपयनं गोविंद दामोदर माधव्याति। दुर्वारवाक्यन परिगृहे कृष्ण मृगीवः भीता तु कथनं कथा शिचतः सभान् प्रविष्टा मानसा जुहाव गोविंद दामोदर माधव्याति। श्री कृष्ण राधावर गोकुलेश गोपाल गोवर्धन नाथ विष्णु जीवे पिभस्वामृतमेत देव गोविंद दामोदर माधव्याति। श्रीनाथ विश्वस्वभर विश्वमूर्ते शिवदेव की नंदन दैत्य शत्रु जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति। गोपीपते कंसरिपो मुकुंद लक्ष्मीपते केशव वासुदेव जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति। गोपी जन्नाह्लादकर व्रजेश गोचारणारण्य कृत प्रवेश जीवे पिब स्ववामृतमेत देव गोविंद दामोदर माधव्याति प्रवेश विश्वाम्बर कट्ट भारे वैकुंठ नारायण चक्रपाणि जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति हरे मुरारी मधुसूदनाथ श्री राम सीतावर रावणाडे जीवे प्रभ स्ववामृतमेत देव गोविंद दामोदर माधव्याति श्री यादवेन्द्राद्रि धरामभुजाक्षः घो गोप गोपी सुखदान दक्ष जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति धरा भरोततारण गोपे गोपवेश बिहार लीलाकृत बंधु शेष जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति भकी बाकाधासुरधेनुकारे केशी तृणावर्त विघातक्षः जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति श्री जानकी जीवन रामचंद्र निशाचारे भारत ग्रजेश जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति नारायणनंत हरे नारसिंह प्रहलाद भागा हर हे कृपालु जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति लीला मनुष्य कृति राम रूप प्रताप दासीकृत सर्वभूप जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति श्री कृष्ण गोविंद हरे मुरारी हे नाथ नारायण वासुदेवा जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति वक्तनतुनं समर्थोऽपि न वक्ति कश्चिदहो जनानं व्यवसानाभिमुख्यनं जीवे पिब स्वामृतमेत देव गोविंद दामोदर माधव्याति हरे कृष्णा हरे कृष्णा हरे कृष्ण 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 हरे हरे राधे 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 राधे।